कालभूतकर्तृभक्तवत्सलं वन्दयामि नारसिंह सरस्वतीश पाहि माम्। व्योमनापवायुतेजभूमिकर्त्वमीश्वरं कामक्रोधमोहरहित सोमसूर्यलोचनं कामिकान्तकामधेनु श्रीगुरुं वन्दयामि नारसिंह सरस्वतीश पाहि माम्। पुण्डरीकायताक्ष पुण्डरेन्दुतेजसं चण्डदुरितकण्ठनाददण्डधारि श्रीगुरुं मण्डलीकमौलिमार्ताण्डवासिताननं वन्दयामि नारसिंह सरस्वतीश पाहि माम्। वेदशास्त्रश्रुत्यपाद आदिमूर्ति श्रीगुरुं नादबिन्दुकलातीतकल्पपादसेव्ययं सेव्यभक्तवृन्दवरद भूय भूय नमाम्यहं वन्दयामि नारसिंह सरस्वतीश पाहि माम्। हस्तयोगतत्त्वनिष्ठदुष्टज्ञानवारिधिं कृष्णवेणीतीरवासपञ्चनदीसङ्गमं कष्टदैन्यदूरभक्तदुष्टकाम्यदायकं वन्दयामि नारसिंह सरस्वतीश पाहि माम्। नारसिंह सरस्वतीश नामाष्टमौक्तिकं पारकृताचार्येण गङ्गाधराख्यसात्मजं कारणीकदेवदीश गुरुमूर्तितोषितं वन्दयामि नारसिंह सरस्वतीश पाहि माम्। नारसिंह सरस्वतीश अष्टकञ्चयं पठेत् घोरसंसारसिन्धुतारणाख्यसाधनं सारज्ञानदीर्घायुरारोग्यादिसम्पदं चारुवर्गकाम्यलाभनित्यमेव यः पठेत् चारुवर्गकाम्यलाभनित्यमेव यः पठेत् चारुवर्गकाम्यलाभनित्यमेव यः पठेत्। कोट्यर्कवं कोटिसुचन्द्रकान्तं विश्वाश्रयं देवगणार्चिताङ्घ्रिं भक्तप्रियं त्वत्त्रिसुतं वरेण्यं वन्दे नृसिंहेश्वर पाहि मां त्वम्। मायातमोकं विघ्नगुणाढ्यं श्रीवल्लभं चैकृतभिक्षुवेषं सदृप्तसेव्यं वरदं वरिष्ठं वन्दे नृसिंहेश्वर पाहि मां त्वम्। कामादिषण्मद्मगजाङ्कुशं त्वम् आनन्दगन्धं परतत्त्वरूपं सद्धर्मगुह्ये विधृतावतारं वन्दे नृसिंहेश्वर पाहि मां त्वम्। सूर्येन्दुकं सज्जनकामधेनुं वृषोद्य पञ्चात्मकभूतमस्मान् हृदेति यस्मिन् नमते समेति वन्दे नृसिंहेश्वर पाहि मां त्वम्। रक्ताब्दपत्रायतकान्तनेत्रं सद्दण्डकुण्डिपरिहापितागं स्मितस्मितजोष्णमुखेन्दुशोभं वन्दे नृसिंहे।